श्री गणेशाय नमः। अथ पञ्चमोऽध्यायः। Ah।
नंदनंदे नम नम कुे गिरीचराजानंदे नमो नम इमलभ्यो धन्यवाई गो नमो नम धन्यवाभ्यो नमो नम आयचरभ्यो नमो नम नमो नम सो नमो नम कयानेचो नमो नम ठीक नमो नम सभाभ्यो नमो नम उत्सव्यो नमो नम नमो नम उदाधिंगेव नमो नम गणेभ्यो नमो नमो राधेभ्यो नमो नम ऋषेभ्यो विश्ववति नमो नमो विरूपेभ्यो विश्वरूपे नृचवो नमो नम चो नमो नमो रिव्य पारदे चो नमो नम चिया दंड चो नमो नमो माधवते चो नम नम सक्षव्योरदारे चो नमो नम कुरारे व्यामारे चो नमो नम निगारे ज्येष्ठेभ्यो नमो नम कलिव्यो मृगयुगो नमो नम कव्यासमिभ्यो नमो नमो भवाय चरुद्राय च नम सर्पाय च पशुपदये च नमो नीलग्रीवाय च त्रिकण्ठाय च नम कपर्दिने च बिम्बकेशाय च नम य धन्वने च नमो गिरिशयाय चिष्टाय च नमो मेष्टमाय चे कुमते च नमो वृतवाय च वामनाय च नमो रहदे च परिकीयदे च नमो वृद्धाय च व्रदे च नमो ज्ञाय च प्रथमाय च नम आदरे चिराय च नम शीघ्राय च दिव्याय च नम पौर्ण्याय च पूर्णाय जय च नागेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नम पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जयन्याय च उज्ञाय च नम सोभ्याय च प्रतिपद्याय च नमो जाम्याय च क्षेम्याय च नम लोक्याय च वशान्याय च नम पूर्वज्याय च कल्याय च नमो वन्याय च कृत्याय च नम श्रवाय च प्रतिद्रवाय च नम आरुणाय च सुरताय च नम सूराय च वेणिने च नमो मिल्मिने च कवचिने च नमो कर्मिणे च पर्वतिने च नम रुदाय च रूपसेनाय च नमो दुन्दुभ्याय च अनन्याय च नमो नित्यवे चरमेधाय च नमो निखण्डिरे चे मुदिमते च नमस्ते क्रेकवे चायुधिये च नमः स्वायुधाय च सुधन्वने च नमः आरुद्याय च वध्याय च नमः काच्याय च नित्याय च नमः कुल्याय च दस्याय च नमो नागेयाय च वैसन्दाय च नमः कोप्याय च वद्याय च नमो
ज्ञाय च नमो वेद्याय च विद्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च हेज्ञाय च नमो वास्तव्याय च वास्तुकाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः दन्तवे च पशुपतये च नमः उग्राय च भीमाय च नमः देवताय च दूरे पदाय च नमो अन्ते च नियते च नमो वृक्षेभ्यो हरिकेतेभ्यो नमस्ताराय नमः गन्धवाय दमयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमः वाज्याय च वाज्याय च नमः शरणाय चोत्तरणाय च नमस्तेभ्याय च कुल्याय च नमः सत्याय च फेन्याय च नमः शीतव्याय च प्रवाह्याय च नमः किद्वंशिनाय दक्षयणाय च नमः कपर्दिनेदपुरस्तये च नमः हिरण्याय च प्रपद्याय च नमो व्रज्याय च भोष्याय च नमस्तल्प्याय च गेजाय च नमो प्रजाय च निवेद्याय च नमः तात्याय च गर्भरेजाय च नमः सुव्याय च हर्याय च नमः आगुण्याय च राजस्याय च नमो लोक्याय चोलव्याय च नमः पूर्व्याय च गोर्व्याय च नमः पर्णाय च पर्णस्वराय च नमः उद्गुणमानाय च विघ्नते च नमः पापिदते चोरपिदते च नमः इभुर्भ्यो धनुकृतश्च नमो नमो वाकिरीतेभ्यो देवानागुन्द्रेभ्यो नमो विचिनवत्येभ्यो नमो वीक्षिणेभ्यो नमः निहतेभ्यः राते अन्धपदे दर्दीरलोहित पातां प्रजानामेकां वदूनां मेर्मारो मोचनः किञ्चना मम द इमारुद्राय तवेकवर्दिने च यदि वीराय परामहे मदीः यथाशमसद्विपदे सुपदे ग्रामे अभिन्ननातुरम् मार्जादेरुदिवादनोः शिवादिवाः भेदजि शिवारुदस्य भेदजि तया नो मेरजीवते परिणोदृश्य हे पुर्वृणुत्पुपाये सत्य दुर्मतिरगवायो श्रीरामघवद्भ्यस्वानुवामीकृतोकाय तनयाय मृड नीरुटमशिव नम शिवो नोमना भव परमे वृक्षायुधन्निधाय कृत्रिम्बदान आचरपिन तं निवरदाय विकीर्णविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रत्वं हेतयोन्यमस्मन्निव पन्तुता सहस्रादि सहस्रतो बहो तव हेतयः आदामीदानो भगवः पराचीनं मोगाग्रदि असञ्जाता सहस्राणि जे रुद्रा अधिभोम्यम् एकादुसहस्रयोजने वदन्वानि सन्वदे अस्मिन्महद्यर्णवेन्दरिक्षे भवा अधि एतादुसहस्रयोजने वदन्वानि सन्वदे नीलग्रीवाहातिघण्टाभिवतुं रुद्रा उपत्रिताः एकादुसहस्रयोजने वदन्वानि सन्वदे नीलग्रीवाहातिघण्टाः सर्वा अधः क्षमा
ग्रीवो विलोहिता ते तारुगाजयो जने वदन्नवानि तन्मति ये होतानामधिपतयो पितिकासः कवर्दिनारे तागुङ्गाजयो जने वदन्नवानि तन्मति ये पदाम्बविवक्षय भैरव्रः आयुर्योधः ते तागुङ्गाजयो जने वदन्नवानि तन्मति ये देवानि वरन्ति मृगा पतानि कञ्जिरः ते तागुङ्गाजयो जने वदन्नवानि तन्मति येऽन्ये कुर्यन्ति पापे कोऽपि वदो धनान् ते तागुङ्गाजयो जने वदन्नवानि तन्मति यहेतावन्तश्च भूय भृंसश्च दिशोर्ध्वादिदृष्टिरे ते तागुङ्गाजयो जने वदन्नवानि तन्मति नमो दुर्वेन्द्रो भेदि विजेतां परिगविङ्गवः तेभ्यो दशतराजेर्दश दक्षिण चतुरतिचीर्दशोऽधिचीर्दशोर्वा तेभ्यो नमो अस्तु ते नो वन्तो ते नो मृणयन्तु ते यन्तु तमो गच्छामो वेति तमे प्राञ्जं वेदुमः नमो दुर्गेभ्यो जेन्दरिक्षे जेङ्गां वारयिगवः तेभ्यो दशदक्षिण दशोऽधिचीर्दशोऽध्वा तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृणयन्तु ते जन्तुमो यच्च नो धेष्टितमे पाञ्जं वेदमः नमो सुरेभ्यो जे वृद्यान्येकान्नमि गवः तेभ्यो दशदक्षिण दशदतीचिर्दशोऽधिचिर्दशोऽध्वा तेभ्यो नमो अस्तु ते नो वन्तु ते नो मृळयन्तु ते यन्द्रमाजश्च नो वेति तमे